आञ्जनेयाय नमः। ॐ महावीराय नमः। ॐ हनुमते नमः। ॐ मारुतात्मजाय नमः। ॐ तत्त्वज्ञानप्रदाय नमः। ॐ सीतादेवीमुद्राप्रदाय नमः। ॐ अशोकवनगाक्षेत्रे नमः। ॐ सर्वमायाविभजनाय नमः। ॐ सर्वबन्धविमोक्त्रे नमः। ॐ रक्षो विध्वंसकाराय नमः। असाध्यसाधकस्वामिन् असाध्यं तव किं न रामदूत, कृपा सिन्धो मत्कार्यं साधय प्रभे। ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमन्त प्रचोदयात्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय।